जय श्री कृष्ण। विंशः सर्गः। सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैः न्यदर्शयत रावणः। मां दृष्ट्वा नागनासोरु गुहमानास्तनोधरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि। कामये त्वां विशालाक्षि बहुमन्यस्व मां प्रिये। सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे। नेह केचिन्मनुष्या वा राक्षसा कामरूपिणः व्यपसर्पतु ते सीते भयं मत्तः समुत्थितं। स्वधर्मो रक्षसां भीरु सर्वथैव न संशयः। गमनं वा परस्त्रीणां हरणं सम्प्रमत्य वा। एवं चैतधकामान् तु न त्वां सप्रक्ष्यामि मैथिली। कामं कामशरीरे मे यथा कामं प्रवर्ततां। देवि नेह भयं कार्यं मयि विश्वसि हि प्रिये। प्रणयस्व च तत्त्वेन मयिवं भूशोकलालसा। एकवेणीधरा शय्या ध्यानं मलिनमम्बरम्। अस्तानेऽप्युपवासश्च नैतान्यौपायिकानि ते। विचित्राणि च माल्यानि चन्दनान्यगरूणि च। विविधानि च वासांसि दिव्यान्याभरणानि च। महार्हाणि च पानानि शयनान्यासनानि च। गीतं नृत्यं च वाद्यं च लभ मां प्राप्य मैथिली। स्त्रीरत्नमसि मैवं भूः कुरु गात्रेषु भूषणं। मां प्राप्य हि कथं नु स्यात् त्वम् अनर्हासु विग्रहे। इदं ते चारु सञ्जातं यौवनं यदि वर्तते। यततीतं पुनर्नैति स्रोतः शीघ्रमपामिव। त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृक्। न हि रूपोपमा त्वन्या तवास्ति शुभदर्शने। त्वां समासाद्य वैदेही रूपयौवनशालिनीं। कप्पुमानतिवर्तेत साक्षादपि पितामहः। यद्यत् पश्यामि ते गात्रं शीतांशु सदृशानने। तस्मिंस्तस्मिन् मृदुश्रोणी चक्षुर्मम निबध्यते। भव मैथिली भार्या मे मोहमेनं विसर्जय। बह्वीनाम् उत्तमस्त्रीणां ममाग्रमहिषी भव। लोकेभ्यो यानि रत्नानि सम्प्रमत्याहृतानि मे। तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते। विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी। नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत्। पश्य मे सुमहद्वीर्यम् अप्रतिद्वन्द्वमाहवे। हसकृत्संयुहे भग्ना मया विमृदितध्वजाः। अशक्ता प्रत्यनीकेषु स्थातुं मम सुरासुराः। च मां क्रियतामद्य प्रतिकर्म तवोत्तमं। सप्रभान्यवसज्यन्तां तवाङ्गे भूषणानि च। साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्मणा। प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने। भुङ्क्ष्व भोगान् यथा कामं पिब भीरुरमस्व च। यथेष्टं च प्रयच्छ त्वं पृथिवीं वा धनानि च। रमस्व मयि विस्रब्धा दृष्टं माज्ञापयस्व च। मत्प्रभावाल्ललन्त्याश्च ललन्तां बान्धवास्तव। रिद्धिं ममानुपश्य त्वं श्रियं भद्रे यशश्च मे। किं करिष्यसि रामेण
सुभगेर्चिरवाससा निक्षिप्तविजयो रामः गतश्रीर्वनगोचरः व्रतिस्तण्डिलशायी च शङ्के जीवति वानवा न हि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलप्स्यते पुरोभलाकैरसितैः मेघैर्ज्योत्स्नामिवावृतां न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघवः हिरण्यकशिपुकीर्तिम् इन्द्रहस्तगतामिव चारुस्मिते चारुदती चारुनेत्रे विलासिनी मनोहरसि मे भीरु सुपर्णपन्नगं यथा क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां त्वां दृष्ट्वा स्वेषु धारेषु रतिं नोपलभाम्यहम् अन्तःपुरनिवासिन्यः श्रियः सर्वगुणान्विताः यावत्यो मम सर्वासाम् ऐश्वर्यं कुरु जानकी मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यथा यानि वैश्रवणे शुभ्रू रत्नानि च धनानि च तानि लोकांश शुश्रोणि मां च भुङ्क्ष्व यथा सुखम् न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यः तेजसा यशसापि वा पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि लललने यथा सुखं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 20 सर्गः। Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.